श्रीसुग उवाच वृष्टीनां प्रवरो मंत्री कृष्णस्य दगिदः सखा शिष्यो बृहस्पति साक्षात् उद्धवो बुद्धिसत्तमः तमाह भगवान् प्रेष्टं भक्तमेकान्तिनं क्वचित् गृहीत्वा पाणिना पाणिं प्रपन्नार्तिहरो हरिः गच्छोद्धवे व्रजं सौम्ये पित्रोर्नौ प्रीतिमावहे गोपीनां मद्वियोगाधिं मत्संदेशैर्विमोचये तामन्मनस्काः मत्प्राणाः मदर्थे त्यक्तदैहिकाः मामेव दयितं प्रेष्ठम् आत्मानं मनसा गताः ये त्यक्तलोकधर्माश्च मदर्थे तान् विभर्म्यहं मयिदाः प्रेयसां प्रेष्ठे दूरस्थे गोकुलस्त्रियः स्मरन्त्योऽङ्ग विमुह्यन्ति विरह उत्कण्ठे विह्वलाः धारयन्त्यधिकृच्छ्रेण प्रायः प्राणान् कथञ्जन प्रत्यागमन संदेशैः वल्लव्यो मे मदात्मिजाः श्रीसुग उवाच इत्युक्त उद्धवो राचल्ने संदेशं भर्तुरादृतः आदाय रथमारुह्ये प्रगजौ नन्दगोकुलं प्राप्तो नन्दव्रजं श्रीमाने निम्लोचति विभावसौ छन्दजान प्रविशतां पशूनां खुररेणुभिः वासितार्थेऽपि उद्यद्भिः नादितं सुष्टुभिर्मृषैः धावन्तीभिश्च वास्राभिः ऊधो वारैः स्ववत्सकाने इतस्ततो विलङ्घब्धिः गोवत्सैः मण्डितं सीतैः गोदोगशब्दाभिरवं वेणूनां निःस्वरेण च गायन्तीभिश्च कर्माणि शुभानि बलकृष्णयोगो स्वलङ्कृताभिर्गोपीभिः गोपैश्च सुविराजितम् अग्निर्कथ अग्निर्कातिथि गोविप्रभृतिदेवार्चनान्विधैः धूपदीपैश्च बाल्यैश्च गोपावासैर्मनोरभं सर्वतः पुष्पितवनं द्विजालिकुलनादितं हंसकारण्डवाकीर्णैः पद्मषण्डैश्च मण्डितं तवागतं समागम्ये कृष्णस्यानुचरं प्रियं नन्दः प्रीतः परिष्वज्ये वासुदेवधियार्चयति बोधितं पदमान्येन संविष्टं कशिपौ सुखं गतश्रमं पर्यपृच्छते पादसंवाहनादिभिः कच्चिदङ्गमहाभागे सखानः शूरनन्दनः आस्ते कुशल्यपत्याब्धिः युक्तो मुक्तः सुकृद्वदः दिष्ट्या कंसो हतत्वापः सानुगस्वेन पाप्मना साधूनां धर्मशीलानां यदूनां ज्येष्ठिः सदा अभिस्मरति नः कृष्णः मातरं सुहृदः सखीन् गोपान् व्रजं च आत्मनाथं गावो बृन्दावनं गिरिम् अप्यायास्यति गोविन्दः स्वजनान् सकृदीक्षितुं तर्हि द्रक्ष्याम तद्वक्त्रं सुनसं सुस्मितीक्षणं दावाग्नेर्वातवर्षाच्च वृषसर्पाच्च रक्षिताः दुरत्यजेभ्यो मृत्युभ्यः कृष्णेन सुमहात्मना स्मरतां कृष्णवीर्याणि लीलापाङ्गनिरीक्षितं हसितं भाषितं चाङ्ग सर्वान् शिथिलाक्रियाः सरिच्छैलवनोद्देशान् मुकुन्दपदभूषितान् आक्रीडान् ईक्षमाणानां मनोजाति तदात्मतां सरिच्छैलवनोद्देशान् मुकुन्दपदभूषितानि आक्रीडान् ईक्षमाणानां मनोजाति तदात्मतां मन्ये कृष्णं च रामं च प्राप्ताविह सुरोत्तमं सुराणां नगदर्थाजे गर्गस्य वचनं यथा कंसं नागायुधप्राणं मल्लौ गजपतिं तथा अवधिष्ठां लीलजैव पशूनिव मृगाधिपः तालत्रयं महासारं धनुर्यष्टिमिवेभराट् बभन्दैकेन हस्तेन सप्ताहं अदधा गिरिम् प्रलम्बो धेनुगोरिष्टस्तृणावृत्तो भगादयः दैत्यासुरासुरजितो हन्हता येनेह लीलया श्रीसुग उवाच इति संस्मृत्य संस्मृत्य नन्दः कृष्णानुरक्तधीः अत्युत्कण्ठोऽभवत्तूष्णीं प्रेमप्रसरविह्वलः यशोदा वर्ण्यमानानि पुत्रस्य चरितानि च शृण्वन्त्यश्रून्यवास्राक्षी स्नेहस्नुतपयोधरा तजोरित्थं भगवती कृष्णे नन्दयशोदयोः वीक्ष्यानुरागं परमं नन्दमाहोद्धवो मुदा उद्धव उवाच युवां श्लाघ्यतमौ नूनं
देहिनामिगमानदा नाराजने अखिल गुरौ यत्कृता मतिरीदृशी एतौ हि विश्वस्य च बीजयोनि रामो मुकुन्दः पुरुषप्रधानम् अन्वीयभूतेषु विलक्षणस्य ज्ञानस्य चेशाद इमो पुराणौ यस्मिन् जनप्राणवियोगकाले क्षणं समावेश्य मनो विशुद्धं निर्हृत्य कर्माशयमासु याति परं गतिं ब्रह्मवजोर्कवर्णः तस्मिन् भवन्तावखिलात्महेतौ नाराजने कारणमर्त्यमूर्तौ भावं विधत्तां नितरां महात्मन्ने किं वा वसिष्ठं युवयोः सुकृत्यम् आगमिष्यत्यदीर्घेण कालेन व्रजम् अच्युतगा प्रियं विधास्यते पित्रोः भगवान् सात्वतां बदिः हत्वा कंसं रङ्गमध्ये प्रतीपं सर्वसात्वतां यदाघवः समागत्ये कृष्णः सत्यं करोति तत् मा खिद्यतं महाभागौ द्रक्ष्यतः कृष्णमन्दिके अन्तर्हृदि स भूतानां नास्ते ज्योतिरिवेधसि न ह्यस्यास्ति प्रियः कश्चिन्नाप्रियो वास्त्यमानिनः नोत्तमो नाथमो नापि समानस्यासमोऽपि वा न माता न पिता तस्य न भार्या न सुतादयः नात्मीयो न परश्चापि न देहो जन्म एव च न चास्य कर्म वा लोके सवसन्मिश्रयोनिषु क्रीडार्थस्योऽपि साधूनां परित्राणाय कल्पते सत्त्वं रजस्तमयिति भजते निर्गुणो गुणान् क्रीडन् अतीतोऽत्र गुणैः सृजत्यवतिहन्त्यजहाग यथा भ्रमरिया दृष्ट्या भ्राम्यतीव महीयते चित्ते कर्तरि यत्राप्ता कर्तेवाहं धिया स्मृतः युवयोरेव नैवाजमात्मजो भगवान् हरिः सर्वेषाम् आत्मजो ह्यात्मा पिता माता स ईश्वरः दृष्टं सुतं भूत भवद्भविष्यति स्थास्नुश्चरिष्टुर्महदल्पगं च विनाच्युताद् वस्तुतरां न वाच्यं सजीवे सर्वं परमार्थभूतः एवं निशासा ब्रुवतोर्व्यचीतानन्दस्य कृष्णानुचरस्य राजन्ने गोप्यः समुत्थाय निरूप्य दीपान् वास्तून् समव्यर्च्यदधीन्यपं तन्ने तादीपदीप्तैः मणिभिः विरेजु रज्जु विकर्षद्भुजकङ्कणस्रजः चलन्नितम्बस्तनहारकुण्डलत्रिषत्कपोलारुणकुङ्कुमाननाः उद्गायतीनामरविन्दलोचनं व्रजाङ्गनानां दिवमस्पृशध्वनिः दध्नश्च निर्मन्थनशब्दमिश्रितो निरस्य तेजेन दिशाममङ्गलं भगवत्युदिते सूर्येनं दद्वारि व्रजौघसः दृष्ट्वा रथं शातकौम्भं कस्याजमिति चाब्रुवं नि अक्रूर आगतः किं वा यः कंसस्यार्थसाधकः येन नीतो मधुपुरीं कृष्णः कमललोचनः किं साधयत्यस्माभिः भर्तुः प्रेतस्य निष्कृतिम् इति स्त्रीणां वदन्तीनाम् उद्धवोगात् कृतान् हि यः श्रीहरे नमः श्रीहरे नमः श्रीहरे